किम् पुनर्ब्राह्मणाः पुण्या भक्तारादर्शयस्तथा अनित्यमसुखं लोकम् इमम् प्राप्य भजस्व मा किम् पुनः ब्राह्मणाः पुण्याः भक्ताः राजर्षयः तथा अनित्यम् असुखं लोकम् इमं प्राप्य भजस्व माः पुण्याः पुनर्ब्राह्मणाः पुण्याः भक्ताराजर्षयस्तथा भक्तार शयस्तथा अनित्यमसुखल्लोकम् अनित्यम सुखल्लोकम् इमम् प्राप्य भजस्व माम् इमम् प्राप्य भजस्व माम् किम् पुनर्ब्राह्मणाः पुण्या भक्ता राजशयस्तथा किम् पुनर्ब्राह्मणाः पुण्याः भक्ता शयस्तथा अनित्यमसुखल्लोकमिमम् प्राप्य भजस्व माम् अनित्यमसुखल्लोकमिमं प्राप्य भजस्व माम् किं पुनर्ब्राह्मणाः पुण्याः भक्ता राजर्षयस्तथा अनित्यमसुखल्लोकमिमं प्राप्य भजस्व माम् किं पुनर्ब्राह्मणाः पुण्या भक्ता राजर्षयस्तथा अनित्यमसुखल्लोकमिमं प्राप्य भजस्व माम्